ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिजत्रः स्थिरैरङ्गैस्तुष्ट्वा सस्तनो भीर्यशेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः। ॐ स्वस्ति न पूषा विश्ववेदाः। ॐ स्वस्ति नस्तास्त्रो अरिष्टनेभिः। स्वस्ति न बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्तं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानोमं शिष्यम् अवपश्चात्तात् अवपुरस्तात्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं तत्त्वो जायते सर्वं जगदितं तत्त्वस्तिष्ठति सर्वं जगदितं त्वयि लयमेष्यति सर्वं जगदितं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमारुतस्य ब्रह्मभूर्वास्वरो गणादिं पुरमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धे दुलसितं तारेण रुद्धम् एतत्तव मनस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं सहितः सन्धिः सैषः गणेशविद्यः गणकऋषिः निःसृद्गायत्रीछन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः
प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणम् रदं च वर्धं हस्तै बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्तेस्तु अस्तु लम्बोदरायै एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। फलश्रुति एतत् अथर्वशीर्षयोधिते स ब्रह्मभूयाय कल्पते स सर्वविघ्नर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायं दीयानो दिवसकृतं पापं नाशयति प्रातर्दीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयोजानोः अपापो भवति धर्मार्थकामं मोक्षं च विन्दति इदम् अथर्वशीर्षम् अशिष्यां न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्र अवर्तनात् यं यं कामं धीते तं तं तवनेन साधयेत् अनेन गणपति विषञ्चति स वाग्मी भवति चतुर्थ्यां मनश्च जपति स विद्यावान् भवति इतर्थवर्णं वाक्यं ब्रह्माद्यवर्णं न विद्यात् न विभेति कदाचिनीति यो दुर्वाङ्कुरे यजति स वैश्रवणो भवति यो लार्जै यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं वाप्नोति या सा समिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणानां सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधो वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषदः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं कर्वावहि तेजस्विना वधितमस्तु मां विद्विषावहि ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिजत्रः स्थिरैरङ्गैस्तुष्ट्वा सस्तनो धीर्यक्षेम देवहितं यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः ॐ स्वस्ति न पूषा विश्ववेदाः ॐ स्वस्ति नस्तास्त्रो अरिष्टनेभिः स्वस्ति नो बृहस्पतिर्ददातु ॐ
शांति शांति शांति। जय श्री गणेश।